नमो नमः। सर्वेषां नमस्काराः। अहमत्र रा गुरुप्रसादः भवतां संस्कृतभाषा शिक्षणाय भवतां पुरतः समुपस्थितोऽस्मि। अस्माकं पुण्यतमदेशस्य भारतस्य प्रतिष्ठासु अर्थात् गौरवेषु अन्यतमे द्वे वर्तेते। एका संस्कृतभाषा, अपरा संस्कृतिः च। अस्माकं भारतस्य समृद्धस्य सांस्कृतिकज्ञानस्य कुञ्जिकां धारयति इयं संस्कृतभाषा। प्रायः सकलभाषापरिवारस्य मातृरूपा अस्ति इयं संस्कृतभाषा। मानवस्य व्यक्तित्वस्य विकासाय, उत्तमनागरिकतायाः संवर्धनाय च भाषा इयम् अत्यन्तम् उपकरोति। इमां संस्कृतभाषाम् अनुवादग्रन्थसाहाय्यं विना अभ्यसितुं शक्नुमः किम् इति सन्देहः समेषां मनसि समुदेति। भाषा च इयं दुर्ग्रह। अस्याः भाषायाः शिक्षणम् अतीव कठिनम् इत्यादिकं वयं चिन्तयामः, परन्तु न तथा। भारतीय विज्ञान परंपरया इंडियन नॉलेज सिस्टम इत्यनया अनुदर्शिते मार्गे सिद्धांत ज्ञान प्रतिष्ठानम सिद्धांत नॉलेज फाउंडेशन इत्यनया संस्थया संस्कृत 1 इति योऽयं संस्कृत पाठ्यक्रमः वर्तते, सः केवलम् अल्पे एव काले आत्मपरिचयादारभ्य वार्तालापपर्यन्तं संस्कृतभाषायां भाषितुं नूतनया प्रणाल्या विनिर्मितोऽस्ति इति सानन्दं विनिवेद्यते। एतस्मिन् पाठ्यक्रमे संस्कृतभाषा माध्यमेनैव संस्कृतभाषाम् अभ्यसितुं प्रारम्भं कुर्मः। धन्यवादाः। आगच्छन्तु, संस्कृतं पठामः। चित्रं पश्यन्तु। चित्रे वामपार्श्वे किमस्ति? आसन्दः अस्ति। आसन्दः। आसन्दे किं कुर्मः? उपविशामः। उपविशामः। आसन्दे किं कुर्मः? उपविशामः। आसन्दः। आसन्दः। सुखेन उपविशामः खलु? अस्तु। दक्षिणपार्श्वे पश्यन्तु, किमस्ति? चषकः। चषकः। चषके किमस्ति? जलमस्ति। जलं पिबामः। चित्रं पश्यन्तु। पुरतः इति लिखितमस्ति। किं लिखितमस्ति? पुरतः। पुरतः इत्यस्य अर्थः पुरतः। वाक्यं पश्यन्तु। गृहस्य पुरतः कार्यानम् अस्ति। गृहस्य पुरतः कार्यानम् अस्ति। अर्थः अवगतः वा? गृहमस्ति, गृहस्य पुरतः कार्यानम् अस्ति। कार्यानस्य पुरतः युवकः अस्ति। एकः मनुष्यः तत्र तिष्ठति खलु, सः युवकः। सः कुत्र अस्ति? कार्यानस्य पुरतः युवकः अस्ति। चित्रं पश्यन्तु।
चित्रे वामपार्श्वे कः अस्ति? जानन्ति वा? आं जानन्ति। शशकः। कः? शशकः। शशकः कथं गच्छति? अर्थात शशकः कथं गच्छति? वेगेन गच्छति वा? शीघ्रं गच्छति वा? मंदं गच्छति वा? शनैः गच्छति वा? कथं गच्छति? शशकः वेगेन गच्छति, शीघ्रं गच्छति खलु? कथं गच्छति? शीघ्रं गच्छति। अर्थात शशकेन कथं गम्यते इति वक्तुं यः शब्दः प्रयुज्यते अस्माभिः तदेव क्रियाविशेषणम् इति उच्यते। कथं लेखनं कर्तव्यं? त्रि इतिवत् आङ्गले संस्थाप्य, त्रि इतिवत् आङ्गले संस्थाप्य लघुदण्डः, लघुदण्डः अनन्तरम् एवं रूपेण दण्डः लेखनीयः, वर्टिकल् लैन् स्थापनीयः। त्रि एवं लघुदण्डः एवं उपरितः अधः पर्यन्तम् एकः दण्डः स्थापनीयः। तस्य उपरि, अक्षरस्य उपरि शिरोरेखा स्थापनीया। चित्रं पश्यन्तु। चित्रे विषयत्रयं दत्तमस्ति। आदौ वामपार्श्वे किं लिखितमस्ति? भवान् भारतीयः। उपरि कश्चन पुरुषः अस्ति खलु, सः वदति भवान् भारतीयः। अवगतं वा? भवान् भारतीयः। भवन्तौ द्वौ, भवन्तौ भारतीयौ द्विवचने, एवं बहुवचने दक्षिणपार्श्वे पश्यन्तु। सः वदति, उपरि विद्यमानः पुरुषः वदति भवन्तः, त्रयः सन्ति खलु, अतः भवन्तः भारतीयाः